रागयोगभाग्यज्ञानभक्तिसिद्धिकी श्रीकृष्ण अष्टोत्तरशतनामावलिः कस्तूरीतिलकं ललाटपलके वक्षस्तले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कनम् सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठे च मुक्तावली गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणी ॐ श्रीकृष्णाष्टोत्तरशतनामावली ष्णाय नमः ॐ कमलनादाय नमः ॐ वासुदेवाय नमः ॐ सनातनाय नमः ॐ वसुदेवात्मजाय नमः ॐ पुण्याय नमः ॐ लीलामानुषविग्रहाय नमः ॐ श्रीवत्सकौस्तुभदराय नमः ं यशोदावत्सलाय नमः ॐ हराय नमः वं चतुर्भुजात्तचक्रासि गदा शङ्काज्युदायदाय नमः ॐ देवकीनन्दनाय नमः ॐ श्रीशाय नमः ॐ नन्दगोपप्रियात्मजाय नमः यमुना यमुनावेगसंहारिणे नमः वों बलभद्रप्रियानुजाय नमः वों पूतनाजीवितहराय नमः वों शकटासुरभञ्जनाय नमः वों नन्दव्रजजनानन्दिने नमः वों सच्चिदानन्दविग्रहाय नमः वों नवनीतप्रियाय नमः ं नवनीतनटाय नमः ॐ अनगाय नमः वों नवनीतनवाहाराय नमः वों मुचुकुन्दप्रसादकाय नमः वों षोडशस्त्रिसहस्रेशाय नमः ॐ त्रिभङ्गिने नमः ॐ मधुराकृतये नमः ं सुखवागमृतावे नमः वों गोविन्दाय नमः वो योगिनां पतये नमः वं वत्सवाटिचराय नमः वों मनन्ताय नमः वों देनुकासुरभञ्जनाय नमः वों, वों तृणीकृतृणावत्ताय नमः ॐ यमलार्जुनभञ्जनाय नमः वं उत्तालोत्तालभेत्रे नमः वों तमालश्यामलाकृतये नमः ॐ गोपगोपीश्वराय नमः ॐ योगिने नमः ॐ कोटिसूर्यसमप्रभाय नमः ॐ लीलापतये नमः ओं परञ्ज्योतिषे नमः ॐ यादवेन्द्राय नमः ॐ यदुद्वहाय नमः ॐ वनमालिने नमः ॐ पीतवाससे नमः ॐ पारिजातापहराय नमः ॐ गोवर्धनाचलोद्धत्रे नमः ॐ गोपालाय नमः ॐ सर्वपालकाय नमः ॐ जाय नमः ॐ निरञ्जनाय नमः ॐ कामजनकाय नमः ॐ कञ्जलोचनाय नमः ॐ मधुग्ने नमः ॐ मधुरानादाय नमः ॐ द्वारकानायकाय नमः ॐ बलिने नमः वो बृन्दावनान्तसञ्चारिणे नमः ॐ तुलसीदामभूषणाय नमः ॐ शमन्तकमनेर्हत्रे नमः ॐ नरनारायणात्मकाय नमः ॐ कुब्जाकृष्णाम्बरधराय नमः ॐ मायिने नमः ॐ परमपुरुषाय नमः ॐ मुष्टिकासुरचानूरमल्लयुद्धविशारदाय नमः ॐ संसारवैरिणे नमः ॐ कंसारये नमः ॐ मुरारये नमः ॐ नरकान्तकाय नमः ॐ मनादिब्रह्मचारिणे नमः ॐ कृष्णाव्यसनकर्षकाय नमः ॐ शिशुपालशिरच्छेत्रे नमः ॐ दुर्योधनकुलान्तकाय नमः ओं विदुराक्रूरवरदाय नमः वं विश्वरूपप्रदर्शकाय नमः वं सत्यवाचे नमः ॐ सत्यसङ्कल्पाय नमः वं सत्यभामारताय नमः ॐ जैने नमः ॐ सुभद्रापूर्वजाय नमः वं विष्णवे नमः ॐ भीष्ममुक्तिप्रदायकाय नमः ॐ जगद्गुरवे नमः ॐ जगन्नादाय नमः ॐ वेणुनादविशारदाय नमः वो वृषभासुरविद्वांसिने नमः ओं बाणासुरकरान्तकाय नमः वो युधिष्ठिरप्रतिष्ठात्रे नमः वं बर्हिबर्हावतंसकाय नमः ओं पाद्यसारदये नमः ॐ अव्यक्ताय नमः ओं गीतामृतमहोदधिये नमः ॐ कालीयफणिमानिक्यरञ्जितश्रीपदाम्बुजाय नमः ओं दामोदराय नमः ओं यज्ञभोक्त्रे नमः ओं दानवेन्द्रविनाशकाय नमः ओं नारायणाय नमः ओं परब्रह्मण्ये नमः ॐ पन्नगासनवाहनाय नमः ॐ वो वस्त्रापहराय नमः ॐ पुण्यश्लोकाय नमः ॐ तीर्थपादाय नमः ॐ वेदवेद्याय नमः ॐ दयानिदये नमः ॐ सर्वतीर्धात्मकाय नमः ॐ सर्वग्रहरूपिणे नमः ॐ परात्पराय नमः